अच्युताय नमः अनंताय नमः गोविंदाय नमः केशव नारायण माधव गोविंद विष्णु मधुसूदन त्रिविक्रम वामन श्रीधर ऋषिकेश पद्मनाभ दामोदर शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्न उपशान्तये ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यं ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओमापः ज्योतिरसः अमृतं ब्रह्मा भूर्भुवः स्वरो ममोपात्त समस्त दुरित जगद्वारा श्री परमेश्वर प्रीत्यर्थं प्रातः संध्या उपाशिष्ये ओम श्री केशवाय नमः आपोहिष्ठामयो भुवः गान ऊर्जे दधातना महेरनाय चक्षसे यो वः शिवतमोरसः तस्य भाजयते हनः क्षतिरिव मातरः तस्मा अरङ्गमामवः यस्य क्षयाय जिन्वथा आपो जनयथा जनः ॐ भूर्भुवः स्वः सूर्यश्च मामन्युश्च मन्युपतयश्च मन्युकृतेभ्यः पापेभ्यो रक्षन्ताम् यद्रात्रया पापमकार्षम् मनसा वाचा हस्ताभ्याम् पद्भ्यामुदरेण शिष्णा रात्रिस्ततवलुम्पतु यत्किञ्च दुरितं मयि इदमहं माममृतयोनौ सूर्ये ज्योतिषि जुहोमि स्वाहा अच्युताय नमः
अनन्ताय नमः अनन्ताय नमः गोविन्दाय नमः गोविन्दाय नमः केशव केशव नारायण नारायण माधव माधव गोविन्द गोविन्द विष्णु कृष्ण मधुसूदन मधुसूदन त्रिविक्रम त्रिविक्रम वामन वामन श्रीधर श्रीधर ऋषिकेश ऋषिकेश पद्मनाभ पद्मनाभ दामोदर दामोदर तधिक्राविन्नो अकार्षम् तदेक्राविन्नो अकारशम् जिष्णोरश्वस्य वाजिनः विष्णोरश्वस्य वाजिनः सुरभिनो मुखाकरत् सुरभिनो मुखाकरत् प्रण आयोगं शितारिषत् आयोगो शितारिषत् आपोहिष्ठामयो भुवः आपोहिष्ठामयो भुवः तान ऊर्जे दधातन तान ऊर्जे ददातन महेरणाय चक्षसे महेरणाय चक्षसे यो वः शिवतमोरसः यो वः शिवतमोरसः तस्य भाजयते हनः तस्य भाजयते हनः उशतीरिव मातरः उशतीरिव मातरः तस्मा अरङ्गमामवः तस्मा अरङ्गमामवः यस्य क्षयाय जिन्वथ यस्य क्षयाय जिन्वत आपो जनयथाचनः आपो जनयता जनः ॐ भूर्भुवः सुवः ॐ भूर्भुवः सुवः ॐ भूर्भुवः स्वः भूर्भुवः स्वः तत्सवितुर्वरेण्यं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् यो नः प्रचोदयात् ॐ भूर्भुवः स्वः भूर्भुवः स्वः तत्सवितुर्वरेण्यं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् यो नः प्रचोदयात् ॐ भूर्भुवः स्वः भूर्भुवः स्वः तत्सवितुर्वरेण्यं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् यो नः प्रचोदयात् ॐ भूः ॐ भूः ॐ भुवः ॐ भुवः ॐ सुवः ॐ सुवः ॐ महः ॐ महः ॐ जनः ॐ जनः ॐ तपः ॐ तपः ॐ सत्यम् ॐ सत्यम् ॐ ॐ तत्सवितुर्वरेण्यं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् यो नः प्रचोदयात् ओमापः ओमापः ज्योतिरसः ज्योतिरसः अमृतं ब्रह्मा तं ब्रह्म भूर्भुवः सुवरो भूर्भुवः सुवरो ममोपात्त मोबात्त समस्त समस्त दुरित दुरित क्षयद्वारा क्षयद्वारा श्रीपरमेश्वर परमेश्वर प्रीत्यर्थं प्रीत्यर्थ कालातीत कालातीत अर्घ्यप्रदान अर्घ्यप्रदान प्रायश्चित्तार्थं प्रायश्चित्तार्थं प्रायश्चित्त प्रायश्चित्त अर्घ्यप्रदानम् अर्घ्यप्रदानं करिष्ये करिष्ये ॐ भूर्भुवः स्वः भूर्भुवः स्वः तत्सवितुर्वरेण्यं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् यो नः प्रचोदयात् ॐ भूर्भुवः सुवः ॐ भूर्भुवः सुवः असावादित्यो ब्रह्मा सावादित्यो ब्रह्मा ब्रह्मैव सत्यम् ब्रह्मैव सत्यम् ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि अच्युताय नमः अच्युताय नमः अनन्ताय नमः अनन्ताय नमः गोविन्दाय नमः गोविन्दाय नमः केशव केशव नारायण नारायण माधव माधव गोविन्द गोविन्द विष्णु
विष्णो विष्णु मधुसूदन मधुसूदन त्रिविक्रम त्रिविक्रम वामन वामन श्रीधर श्रीधर ऋषिकेश ऋषिकेश पद्मनाभ पद्मनाभ दामोदर दामोदर आदित्यं तर्पयामि आदित्यं तर्पयामि सोमं तर्पयामि सोमं तर्पयामि अंगारकं तर्पयामि अंगारकं तर्पयामि बुधं तर्पयामि बुधं तर्पयामि बृहस्पतिं तर्पयामि बृहस्पतिं तर्पयामि शुक्रं तर्पयामि शुक्रं तर्पयामि शनैश्चरं तर्पयामि शनिश्चरं तर्पयामि राहुं तर्पयामि राहुं तर्पयामि केतुं तर्पयामि केतुं तर्पयामि केशवं तर्पयामि केशवं तर्पयामि नारायणं तर्पयामि नारायणं तर्पयामि माधवं तर्पयामि माधवं तर्पयामि गोविन्दं तर्पयामि गोविन्दं तर्पयामि विष्णुं तर्पयामि विष्णुं तर्पयामि मधुसूदनं तर्पयामि मधुसूदनं तर्पयामि त्रिविक्रमं तर्पयामि त्रिविक्रमं तर्पयामि वामनं तर्पयामि वामनं तर्पयामि श्रीधरं तर्पयामि श्रीधरं तर्पयामि ऋषिकेशं तर्पयामि ऋषिकेशं तर्पयामि पद्मनाभं तर्पयामि पद्मनाभं तर्पयामि दामोदरं तर्पयामि दामोदरं तर्पयामि अच्युताय नमः अच्युताय नमः अनन्ताय नमः अनन्ताय नमः गोविन्दाय नमः गोविन्दाय नमः केशव केशव नारायण नारायण माधव माधव गोविन्द गोविन्द विष्णु विष्णु मधुसूदन मधुसूदन त्रिविक्रम त्रिविक्रम वामन वामन श्रीधर श्रीधर ऋषिकेश ऋषिकेश पद्मनाभ पद्मनाभ दामोदर दामोदर शुक्लाम्बरधरं शुक्लाम्बरधरं विष्णुं विष्णुं शशिवर्णं शशिवर्णं चतुर्भुजं चतुर्भुजं प्रसन्नवदनं प्रसन्नवदनं ध्यायेत् ध्यायेत् सर्वविघ्न सर्वविघ्न उपशान्तये उपशान्तये ॐ भूः ॐ भूः ॐ भुवः ॐ भुवः ॐ सुवः ॐ सुवः ॐ महः ॐ महः ॐ जनः ॐ जनः ॐ तपः ॐ तपः ॐ सत्यम् ॐ सत्यम् ॐ ॐ तत्सवितुर्वरेण्यं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् धियो यो नः प्रचोदयात् ओमापः ओमापः ज्योतिरसः ज्योतिरसः अमृतं ब्रह्म अमृतं ब्रह्म भूर्भुवः सुवरो भूर्भुवः सुवरो ममोपात्त पार्थ समस्त समस्त दुरित दुरित जगद्वारा द्वारा श्री परमेश्वर परमेश्वर प्रीत्यर्थं प्रीत्यर्थ प्रातः संध्या प्रातः संध्या गायत्री गायत्री महामन्त्र जपं महामन्त्र जपं करिष्ये करिष्ये प्रणवस्य प्रणवस्य ऋषिर्ब्रह्मा ब्रह्मा देवी गायत्री देवी गायत्री छन्दः छन्दः परमात्मा परमात्मा देवता देवता भूरादि भूरादि सप्तव्याहृतीना सप्तव्याहृतीना अत्रिभृहो अत्रिभृगो उत्सवसिष्ठ सवशिष्ट गौतमकाश्यप गौतमकाश्यप आङ्गीरस आङ्गीरस ऋषयः ऋषयः गायत्री गायत्री पुष्णिक पुष्णिक अनुष्टुप अनुष्टुप बृहती पन्ति प्रतिपन्ति तृष्टुप दृष्टुप जगति छन्दांसि जगति चन्दांसि अग्निर्वायो अग्निर्वायो अर्कवागीश अर्कवागीश वरुण इन्द्र वरुण इन्द्र विश्वे देवा विश्वे देवा देवताः देवताः प्राणायामे प्राणायामे विनियोगः विनियोगः ॐ भूः ॐ भूः ॐ भुवः ॐ भुवः ॐ सुवः ॐ सुवः ॐ महः ॐ महः ॐ जनः ॐ जनः ॐ तपः
सत्यम् ओगुं सत्यम् ॐ ॐ तत्सवितुर्वरेण्यम् तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् धियो यो नः प्रचोदयात् ओमापः ओमापः ज्योतिरसः ज्योतिरसः अमृतं ब्रह्मा अमृतं ब्रह्म भूर्भुवः सुवरो भूर्भुवः सुवरो ॐ भूः ॐ भूः ॐ भुवः ॐ भुवः ॐ सुवः ॐ सुवः ॐ महः ॐ महः ॐ जनः ॐ जनः ॐ तपः ॐ तपः ॐ सत्यम् ॐ सत्यम् ॐ ॐ तत्सवितुर्वरेण्यम् तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् धियो यो नः प्रचोदयात् ओमापः ओमापः ज्योतिरसः ज्योतिरसः अमृतं ब्रह्मा अमृतं ब्रह्म भूर्भुवः सुवरो भूर्भुवः सुवरो ॐ भूः ॐ भूः ॐ भुवः ॐ भुवः ॐ सुवः ॐ सुवः ॐ महः ॐ महः ॐ जनः ॐ जनः ॐ तपः ॐ तपः ॐ सत्यम् ॐ सत्यम् ॐ ॐ तत्सवितुर्वरेण्यम् तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् धियो यो नः प्रचोदयात् ओमापः ओमापः ज्योतिरसः ज्योतिरसः अमृतं ब्रह्मा अमृतं ब्रह्म भूर्भुवः सुवरो भूर्भुवः सुवरो आयात्विति आयात्विति अनुवागस्य अनुवागस्य वामदेव ऋषिः वामदेव ऋषिः अनुष्टुप् छन्दः अनुष्टुप् छन्दः गायत्री देवता गायत्री देवता गायत्री गायत्री आवाहने आवाहने विनियोगः विनियोगः आयातो आयातो वरदा देवी वरदा देवी अक्षरम् अक्षरं ब्रह्म संहितं ब्रह्म संहितं गायत्रीं गायत्री छन्दसां माता छन्दसां माता इदं ब्रह्म जुषस्वनः जुषस्वनः ओजोऽसि ओजोऽसि सहोऽसि सहोऽसि बलमसि बलमसि भ्राजोऽसि भ्राजोऽसि देवानां देवानां धामनामासि रामनामासि विश्वमसि विश्वमसि विश्वायुः विश्वायुः सर्वमसि सर्वमसि सर्वायुः सर्वायुः अभिभूरो अभिभूरो गायत्री गायत्री आवाहयामि आवाहयामि सावित्री सावित्री आवाहयामि आवाहयामि सरस्वती सरस्वती आवाहयामि आवाहयामि सावित्र्या सावित्र्या ऋषिर्विश्वामित्रः ऋषिर्विश्वामित्रः ऋषद्गायत्री छन्दः गायत्री छन्दः सविता देवता सविता देवता गायत्री जपे गायत्री जपे विनियोगः विनियोगः ॐ ॐ भूर्भुवः स्वः भूर्भुवः स्वः तत्सवितुर्वरेण्यम् तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् धियो यो नः प्रचोदयात् ॐ भूर्भुवः स्वः भूर्भुवः स्वः तत्सवितुर्वरेण्यम् तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् धियो यो नः प्रचोदयात् ॐ भूः ॐ भूः ॐ भुवः ॐ भुवः ॐ सुवः ॐ सुवः ॐ महः ॐ महः ॐ जनः ॐ जनः ॐ तपः ॐ तपः ॐ सत्यम् ॐ सत्यम् ॐ ॐ तत्सवितुर्वरेण्यम् तत्सवितुर्वरेण्यं
भर्गो देवस्य धीमहि भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् धियो यो नः प्रचोदयात् ओमापः ओमापः ज्योतिरसः ज्योतिरसः अमृतं ब्रह्म अमृतं ब्रह्म भूर्भुवः सुवरो भूर्भुवः सुवरो उत्तमे उत्तमे शिखरे देवी शिखरे देवी भूम्यां भूम्यां पर्वतमूर्धनि पर्वतमूर्धनि ब्राह्मणेभ्यः ब्राह्मणेभ्यः अभ्यनुज्ञाता अभ्यनुज्ञाता गच्छ देवी गच्छ देवी यथा सुखम् यथासुखम्। ॐ ॐ मित्रस्य मित्रस्य चर्षणीधृतः दर्शनीधृतः श्रवो देवस्य तवो देवस्य सानसिं सानसे सत्यं सत्यं चित्रश्रवस्तमम् चित्रश्रवस्तमम् मित्रो जनान् मित्रोजनान् यातयति यातयति जानन् जानन् मित्रोदाधार मित्रोदाधार पृथिवीं पृथिवीं तद्यां तद्यां मित्रः कृष्टी मित्रकृष्टे अनमिषाभिचष्टे अनिमिषाभिदष्टे सत्याय हव्यम् सत्याय हव्या घृतवत्पिधेम तवद्विदेम रसमित्र समित्र मर्तोऽस्तु अस्तु यस्मान् प्रयस्मान् यस्त आदित्य त आदित्य शिक्षति व्रतेन क्षदव्रतेन न हन्यते न हन्यते न जीयते जीयते तोतो नैनम् तोतो नैनम् अगुंहो अश्नोति गुंहो अश्नोति अन्तितो न दूरात् अन्तितो न दूरात्। ॐ सन्ध्यायै नमः ॐ सन्ध्यायै नमः ॐ सावित्री नमः ॐ सावित्र्यै नमः ॐ गायत्री नमः ॐ गायत्र्यै नमः ॐ सरस्वत्यै नमः ॐ सरस्वत्यै नमः ॐ सर्वाभ्यो देवताभ्यो नमो नमः ॐ सर्वाभ्यो देवताभ्यो नमो नमः कामोकार्षीन् मन्युर्कार्षीन् नमो नमः कामोकार्षीन् मन्युर्कार्षीन् नमो नमः। अभिवादये अभिवादये आङ्गीरस आङ्गीरस अम्बरीष अम्बरीष यव्वनाश्व यवनाश्व त्रयार्षेय त्रयार्षेय प्रवरान्वित प्रवरान्वित हरितगोत्रः हरितगोत्रः आपस्तम्भसूत्रः आपस्तम्भसूत्रः यजुःशाखा शाखा अध्यायी अध्यायी श्रीगणेशशर्मा गणेश शर्मा नामाहम् नामाहम् अस्मि भोः अस्मि भोः। ॐ प्राच्यीदिशे नमः ॐ प्राच्यदिशे नमः ॐ दक्षिणादिदिशे नमः दक्षिणायै दिशे नमः ॐ प्रतीच्यैदिशे नमः ॐ प्रतीचे दिशे नमः ॐ उदीच्यैदिशे नमः ॐ उदीचे दिशे नमः ॐ ऊर्ध्वाय नमः ॐ ऊर्ध्वाय नमः ॐ अधराय नमः ॐ अधराय नमः ॐ अन्तरिक्षाय नमः ॐ अन्तरिक्षाय नमः ॐ भूम्यै नमः ॐ भूम्यै नमः ॐ ब्रह्मणे नमः ॐ ब्रह्मणे नमः ॐ विष्णवे नमः ॐ विष्णवे नमः ॐ मृत्यवे नमः ॐ मृत्यवे नमः ॐ यमाय नमः ॐ यमाय नमः यमाय यमाय धर्मराजाय धर्मराजाय मृत्यवे च मृत्यवे च अन्तकाय च अन्तकाय च वैवस्वताय वैवस्वताय कालाय कालाय सर्वभूतक्षयाय च सर्वभूतक्षयाय च औदुम्बराय औदम्बराय दध्नाय रत्नाय नीलाय नीलाय परमेष्ठिने परमेष्ठिने बृहोदराय गोदराय चित्राय चित्राय चित्रगुप्ताय चित्रगुप्ताय वै नमः वै नमः चित्रगुप्ताय वै नमः चित्रगुप्ताय वै नमः ॐ नम इति ॐ नम इति यमाय धर्मराजाय धर्मराजाय मृत्यवे च मृत्यवे च अन्तकाय च अन्तकाय च वैवस्वताय वैवस्वताय कालाय कालाय सर्वभूत सर्वभूत क्षयाय च क्षयाय च औदुम्बराय औदुम्बराय
पराय दध्नाय रत्नाय नीलाय नीलाय परमेष्टिने परमेष्टिने गृहोदराय गृहोदराय चित्राय चित्राय चित्रगुप्ताय वै नमः चित्रगुप्ताय वै नमः चित्रगुप्ताय वै नमः चित्रगुप्ताय वै नमः ॐ नम इति ॐ नमः इति ऋतगुं सत्यं ततो सत्यं परब्रह्मं परब्रह्म पुरुषं कृष्णपिङ्गलम् पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं ऊर्ध्वरेदं विरूपाक्षं विरूपाक्षं विश्वरूपाय वै नमः विश्वरूपाय वै नमः विश्वरूपाय विश्वरूपाय वै नम ॐ नम इति वै नमः ॐ नमः इति सत्यं ततो सत्यं परब्रह्मं परब्रह्मं पुरुषं कृष्णपिङ्गलम् पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं ऊर्ध्वरेदं विरूपाक्षं विश्वरूपाय वै नमः विश्वरूपाय वै नमः विश्वरूपाय वै नमः विश्वरूपाय वै नमः ॐ नम इति ॐ नमः इति नर्मदाजी नर्मदायै नमः प्रातः प्रातः नर्मदाजी नर्मदायै नमो निशि नमो निशि नमोऽस्तु नमोऽस्तु नर्मदे तुभ्यं नर्मदे तुभ्यं त्राहि मां त्राहि मां विषसर्पतः सर्पतः अपसर्प अपसर्प सर्पभद्रं ते सर्पभद्रं ते दूरं गच्छ दूरं गच्छ महायशाः महायशाः जनमेजयस्य मेधयस्य यज्ञान्ते यज्ञान्ते अस्तीक अस्तीक वचनं स्मरन् वचनं स्मरन् जरत्कारो जरत्कारो जरत्कार्वान् जरत्कार्वान् समुत्पन्न उत्पन्न महायशाः महायशाः अस्तीक अस्तीक सत्यसन्धोमा सत्यसन्धोमा पन्नगेभ्यः पन्नगेभ्यः अभिरक्षतु अभिरक्षतु पन्नगेभ्यः पन्नगेभ्यः अभिरक्षतु ॐ नम इति अभिरक्षतु ॐ नमः इति नमः सवित्रे नमः सवित्रे जगतेकचक्षुषे जगते गचक्षुषे जगत्प्रसूति जगत्प्रसूति स्थितिनाशहेतवे विनाशहेतवे त्रयीमयाय त्रिमयाय त्रिगुणात्मा गुणात्मा धारिणे धारिणे विरिञ्चि नारायण विरिञ्चि नारायण शङ्करात्मने शङ्करात्मने ध्येयः सदा ध्येयः सदा सवितृमण्डल पितृमण्डल मध्यवर्ती मध्यवर्ती नारायण नारायण सरसिजासन सरसिजासन सन्निविष्टः सन्निविष्टः केयूरवान् केयूरवान् मकरकुण्डलवान् मकरकुण्डलवान् किरीटीहारी किरीटीहारी हिरण्मयवपुः हिरण्मयवपुः धृतशङ्खचक्रः शङ्खचक्रः शङ्खचक्र शङ्खचक्र गदापाने गदापाणे द्वारका द्वारका निलयाच्युता जयाच्युता गोविन्द गोविन्द पुण्डरीकाक्ष पुण्डरीकाक्ष रक्ष मां रक्ष मां शरणागतं शरणागत आकाशात् आकाशात् पतितं तोयं पतितं तोयं यथा गच्छति यथा गच्छति सागरं सागर सर्वदेव सर्वदेव नमस्कारः नमस्कारः केशवं प्रति गच्छति केशवं प्रति गच्छति श्रीकेशवं श्रीकेशवं प्रति गच्छत प्रतिगच्छत ॐ नम इति ॐ नमः इति नमस्कारः नमस्कारः अभिवादये विवादये आङ्गीरस आङ्गीरस अम्बरीष अम्बरीष यव्वनाश्व यवनाश्व त्रयाऋषेय त्रयार्षेय प्रवरान्वित प्रवरान्वित हरितगोत्रः हरितगोत्रः आपस्तम्भसूत्रः आपस्तम्भसूत्रः यजुःशाखा शाखा अध्यायी अध्यायी श्रीगणेशशर्मा श्रीगणेशशर्मा नामाहं नामाहम् अस्मि भोः अस्मि भोः कायेन वाचा कायेन वाचा मनसा मनसा इन्द्रियैर्वा इन्द्रियैर्वा बुद्ध्यात्मना वा बुद्ध्यात्मना वा प्रकृते प्रकृते स्वभावात् स्वभावात् करोमि यद्यत् करोमि यद्यत् सकलं परस्मै सकलं परस्मै नारायणायेति नारायणायेति समर्पयामि समर्पयामि ॐ तत्सत् ॐ तत्सत् अच्युताय नमः अच्युताय नमः अनन्ताय नमः अनन्ताय नमः
గోవిందాయ నమః గోవిందాయ నమః కేశవ కేశవ నారాయణ నారాయణ మాధవ మాధవ గోవింద గోవింద విష్ణు కృష్ణ మధుసూదన మధుసూదన త్రివిక్రమ త్రివిక్రమ వామన వామన శ్రీధర శ్రీధర ఋషికేశ శ్రీకేశ పద్మనాభ పద్మనాభ దామోదర దామోదర అద్యానో దేవ సవితః ధ్యానో దేవ సవితః ప్రజావత్సావీ సౌభగం ప్రజావత్సావి సౌభహం పరాదుష్వప్నియగుం శుభ రాజస్వప్నియగో సువ విశ్వాని దేవ సవితః విశ్వాని దేవ సవితః దురితాని పరాశుభ దురితాని పరాసువ యద్భద్రం తన్మ ఆశుభ భద్రం ధన్మహాసువ